नमः सर्वेभ्यः। अस्माकं योगनिष्ठजीवनम् इति वर्गे भवतां सर्वेषां स्वागतम्। अत्र अस्माकं करपत्रं प्रति गमनात् प्राक् किञ्चित् अत्र अद्य वक्तुम् इच्छामि। विपरीतभावना अस्माभिः स्वीकरणीया मानसिकशान्तिं प्राप्तुं। तस्य अर्थः कः इत्युक्ते लोके वयं किम् इच्छामः? लोके लौकिकवस्तुभ्यः सुखं दुःखम् इति तु न इच्छामः। अन्ततो गत्वा वयं किम् इच्छामः इति चेत् मानसिकशान्तिः एव वयं इच्छामः। तर्हि अस्मिन् संसारे जनाः द्विविधाः सन्ति। एकस्मिन् वर्गे के जनाः सन्ति इति चेत् ये अन्यायं कर्तुम् इच्छन्ति, अपि च अन्यस्मिन् विभागे के जनाः सन्ति इति चेत् ये अन्यायं कर्तुं न इच्छन्ति। प्रथमवर्गे ये जनाः सन्ति ये अन्यायं कर्तुम् इच्छन्ति, यदि ते अन्यायं कुर्वन्ति तदानीं ते अन्यायस्य सहनमपि तैः करणीयं भवति। ये अन्यायं न कुर्वन्ति तैः अन्यायस्य सहनं न करणीयं भवति। तर्हि अत्र अन्ततो गत्वा वयं किम् इच्छामः इति चेत् मानसिकसन्तुलनम् एव वयम् इच्छामः। मेण्टल् इक्विलिब्रियम् इति एव वयम् इच्छामः, मानसिकशान्तिः इति। तर्हि मानसिकशान्तिः कथं वयं शान्तिं कथं वयं प्राप्तुं शक्नुमः इत्युक्ते लोके यदा वयं व्यवहारं कुर्मः, जनैः सह यदा व्यवहारं कुर्मः, तदानीं तत्र किमपि जायते येन अस्माकं मनः उपरि गच्छति अथवा अधोभागे गच्छति। यदा सम्भाषणं कुर्मः अन्यैः सह, तदानीं तादृशसन्दर्भः आयाति येन अस्माकं मनः यदि उपरि गच्छति अथवा अधोभागे गच्छति। प्रायेण तु अधोभागे एव गच्छति अस्माकं लौकिकसम्भाषणेन अथवा व्यवहारेण। तर्हि लोके यदा व्यवहारं कुर्मः तदानीमपि अस्माकं मनः कथं सन्तुलितं भवितुम् अर्हति इति प्रश्नः, अथवा कथं स्थापयितुं शक्नुमः, अथवा तत्र मानसिकशान्तिं कथं प्राप्तुं शक्नुमः इति चेत् तत्र वस्तुतः गाढरहस्यमस्ति। कथं स्थापयितुं शक्नुमः इति चेत् तत्र केचन बिन्दवः सन्ति। प्रथमतया यत्र यत्र अस्माकं मनसि तत्र अनुचितभावना आयाति, इत्युक्ते अनुचितभावना आयाति, यथा अन्यं प्रति द्वेषः, ईर्ष्या अथवा किमपि तत्र मनः सम्यक् नास्ति अन्यं दृष्ट्वा इति तादृशभावना यदा अस्माकं मनसि आयाति तदानीम् अस्माभिः विपरीतभावना स्वीकरणीया। टु टेक् आपोसिट् स्टान्स्। कथम् इति एकैकम् उदाहरणं स्वीकृत्य पश्यामः। तर्हि अस्माकं कश्चन स्नेहितः अस्ति अथवा मित्रमस्ति, सः बहु सम्यक् करोति, स्वस्मिन् क्षेत्रे बहु सम्यक् करोति, सः बहु सन्तुष्टः अस्ति। यदा तथा वयं पश्यामः, मित्रः, अस्माकं मित्रं, अस्माकं स्नेहितः सन्तुष्टः अस्ति इति वयं पश्यामः, तदानीम् अस्माकं मनसि ईर्ष्या आगच्छति। सामान्यतया एवमेव भवति। यद्यपि सः तु स्नेहितः अस्ति, तथापि अस्माकं मनसि ईर्ष्या आगच्छति। तदानीम् अस्माकं मनः अधोभागे गच्छति। एवं रीत्या प्रत्येकं सम्भाषणेन अथवा प्रत्येकं सम्पर्केण अस्माकं मनः उपरि गच्छति अथवा अधोभागे गच्छति। तदानीम् अस्माभिः किं करणीयं? यदा एतादृश ईर्ष्या इति भावना अस्माकं मनसि आयाति तदानीम् अस्माभिः किं करणीयम् इति चेत्, तदानीम् अस्माभिः अस्माकं मनसि किं वक्तव्यम् इति चेत्, सः तु बहु सम्यक् कृतवान् आसीत् इति कृत्वा एतत् सर्वं जातं, बहु सम्यक् अस्ति, बहु सम्यक् अस्ति, बहु सम्यक् अस्ति इति अस्माकं मनसि वयं पुनः पुनः वदामः चेत् तदानीम् अस्माकं मानसिकशान्ति सन्तुलिता भवति। अस्माकं मनसि ईर्ष्या न भवति। अपि च एवमपि भवति, केचन जनाः सन्ति ये अस्माकं कृते, तेषां व्यवहारः सम्यक् न भवति। सर्वदा ते अस्माकं कृते दुःखमेव ते ददति। तर्हि तदानीं किं भवति इति चेत्, यदि तेषां
तत्र तेषां तत्र दुःखं भवति, यदा ते दुःखिताः भवन्ति तदानीम् अस्माकं तु सन्तोषः जायते। ओ बहु सम्यक् अस्ति, ओ सः तु दुःखितः अस्ति इति कृत्वा बहु सम्यक् अस्ति, एवमेव स्यात्, सः तु दुष्टः आसीत् इति कृत्वा एवमेव स्यात् इति वयं चिन्तयामः। एवं वयं चिन्तयामः चेत् तदानीम् अस्माकं मनः अधोभागे गच्छति, तत्तु सम्यक् नास्ति। तर्हि तदानीं तस्मिन् सन्दर्भे अस्माभिः किं करणीयम्, अस्माकं मानसिकशान्तिः कथं सन्तुलिता भवेत्, कथं सन्तुलितम् अस्माकं मानसिकशान्तिः सन्तुलिता भवति इति चेत् तदानीं तत्र किं करणीयम् इति चेत् तदानीम् अस्माभिः चिन्तनीयं, ओ सः तु कष्टे अस्ति इति कृत्वा तस्य सः तु कष्टे अस्ति इति सर्वदा अस्माकं मनसि चिन्तनीयम्। ओ सः तु बहु कष्टे अस्ति, एवं न भवेत्, सः तु बहु कष्टे अस्ति, एवं न भवेत् इति एतादृशं वयं पुनः पुनः अस्माकं मनसि चिन्तयामः चेत् तदानीम् अस्माकं मानसिकशान्तिः सम्यक् भवति। यदि तस्य विपरीतभावना यदि वयं स्वीकुर्मः, यदि ओ बहु सम्यक् आसीत्, सः दुःखितः अस्ति इति, बहु सम्यक् अस्ति इति चेत् तदानीं तत्र अस्माकं मनः अधोभागे गच्छति, तत्तु सम्यक्, तादृशव्यवहारः सम्यक् नास्ति। तर्हि विपरीतभावना अस्माभिः स्वीकरणीया। एवमेव कदाचित् किं भवति इति चेत् केचन जनाः सत्कर्माणि कुर्वन्ति, दानं कुर्वन्ति अथवा अन्यस्य सहायं कुर्वन्ति इति बहु किमपि कुर्वन्ति, ते जनाः सन्तुष्टाः भवन्ति, एतत् सर्वं कृत्वा ते सन्तुष्टाः भवन्ति। यदि वयं पश्यामः तदानीम् अस्माकं मनसि पुनः ईर्ष्या आगच्छति अथवा तत्र अस्माकं दुःखं भवति। ओ सः बहु दानं करोति, बहु सन्तुष्टः अस्ति इति दृष्ट्वा अस्माकं दुःखं भवति। तदानीं तत्र किं करणीयं, तदानीं वयं किं चिन्तयामः, ओ सः किमर्थं सन्तुष्टः अस्ति, अहं तु दुःखिता अस्मि, किमर्थं सः सन्तुष्टः अस्ति इति तथा अचिन्तयित्वा अस्माभिः किं करणीयम् इति चेत् अस्माभिः चिन्तनीयं, ओ सः सम्यक् कार्यं करोति, सः बहु उचितं कार्यं करोति इति तस्य प्रोत्साहनम् अस्माभिः करणीयं। सः आनन्दितः अस्ति, एतत् सर्वं कृत्वा सः सन्तुष्टः अस्ति, एतत्तु बहु सम्यक् अस्ति इति तादृशविपरीतभावनां वयं स्वीकुर्मः चेत् तदानीम् अस्माकं मनः सम्यक् भवति। अस्माकं मनसि या ईर्ष्या भवति तदानीं तत्तु सम्यक् भवति। इत्युक्ते अस्माकं जीवनम् एकः सङ्घर्षः अस्ति इत्युक्ते तत्र अस्माभिः सर्वदा सङ्घर्षः करणीयः। प्रत्येकस्मिन् क्षणे अस्माकं व्यवहारः अन्येन सह यदा सः भवति तदानीम् अस्माभिः सङ्घर्षः करणीयः, एतादृशविपरीतभावना अस्माभिः स्वीकरणीया। अपि च तत्र किं भवति इति चेत् कदाचित् अस्माकं मनसि घृणा भवति, अन्यं प्रति घृणा भवति केनचित् कारणेन, भवतु नाम तस्य व्यवहारः अस्माकं कृते सम्यक् नासीत् अथवा तेन कटुवचनम् उक्तम् अथवा अन्यत् यत्किमपि भवतु नाम अस्माकं मनसि अन्यं प्रति कदाचित् घृणा इति भावना भवति। तदानीं किं भवति, अस्माकं मनः अधोभागे पतति। घृणाभावना यदा भवति तदानीम् अस्माकं मनः अधोभागे पतति, तर्हि पापं भवति अस्माकं। तर्हि तत्र तादृशसन्दर्भे अस्माभिः किं करणीयम् इति चेत् तत्र विपरीतभावना, स्नेहभावना अस्माभिः जागरणीया, अन्यं प्रति स्नेहभावना जागरणीया। तर्हि अस्माकं मनसि वक्तव्यं, इत्युक्ते सः पुरुषः सम्यक् अस्ति, तम् अहं तस्य कृते मम प्रीतिः वर्तते इति एवं रीत्या अस्माकं मनसि विपरीतभावनां स्वीकुर्मः चेत् तदानीम् अस्माकं मानसिकशान्तिः सम्यक् भवति। अपि च अन्यः विषयः अस्ति, किम् अस्ति चेत् कदाचित् सर्वेषां मनुष्याणां तत्र क्रोधः इति विषयः तु सर्वेषां स्वाभाविकः अस्ति। कदाचित् अस्माकं क्रोधः भवति, अन्यस्य व्यवहारं दृष्ट्वा अस्माकं मनसि क्रोधः इति भावना जागरिता भवति। तदानीं किं भवति, यदा वयं क्रोधिताः भवामः तदानीं किं भवति इति चेत् अस्माकं बुद्धिः सम्यक् कार्यं न करोति। तदानीम् अस्माकं बुद्धिः सम्यक् कार्यं न करोति, वयं किमपि कर्तुं न शक्नुमः। अस्माकं तस्मिन् सन्दर्भे यदा वयं क्रोधिताः भवामः तस्मिन् सन्दर्भे वयं सम्यक् निर्णयं कर्तुं न शक्नुमः। तर्हि अत्र शिक्षा का इति चेत्
अस्माभिः यः बुद्धिमान् अस्ति सः कदापि क्रोधितः न भवति, कदापि क्रोधितः न भवति। क्रोधः इति तु सम्यक् नास्ति, क्रोधः त्याज्यः अस्ति, क्रोधः न भवेत्, क्रोधः असाधुः अस्ति। तर्हि यदि कश्चन पुरुषः अस्ति, अस्माकं सम्भाषणं भवति तेन सह, सः कदाचित् सः क्रोधितः भवति, केनचित् कारणेन सः क्रोधितः भवति, सः बहु कुपितः अस्ति, तत्र वयं सः कुपितः अस्ति, कुपितरूपेण सः सम्भाषणं करोति, तदानीं यदि वयमपि क्रोधिताः भवामः तदानीं तु अस्माकं मानसिकशान्तिः गच्छति खलु। यदा क्रोधः आयाति तदानीं तु मानसिकशान्तिः न भवति। तर्हि सः अपि क्रोधितः, वयमपि क्रोधिताः, तर्हि तत्र किम् अन्ततो गत्वा किं भवति, यः विषयः अन्ततो गत्वा भवति सः तु समीचीनं नास्ति। तर्हि यदि तत्र अन्यं प्रति यदा अस्माकं सम्भाषणं भवति, सः पुरुषः यदि क्रोधितः अस्ति तदानीं यः बुद्धिमान् पुरुषः अस्ति सः तदानीं क्रोधभावनां त्यजति, सः कदापि कुपितः न भवति। तदानीं किं भवति इति चेत् अस्माकं तु बुद्धिकौशल्यं भवति, वयं सम्यक्तया निर्णयं कर्तुं शक्नुमः। अन्यः यः पुरुषः अस्ति सः कुपितः अस्ति, तस्य तु निर्णयशक्तिः गता, यतोहि क्रोधेन। अतः क्रोधः कदापि न स्यात् अस्माकं मनसि, क्रोधः त्याज्यः। अनन्तरम् अस्ति, तत्र कश्चन पुरुषः अस्ति यस्य पार्श्वे बहु धनम् अस्ति, परन्तु सः धनम् अन्यं प्रति धनं दातुं न इच्छति, स्वस्य कृते एव सः रक्षितुम् इच्छति धनं। तर्हि पुरुषं प्रति अस्माकं व्यवहारः कथं भवेत् इति चेत् तस्य कृते अस्माभिः बहु किमपि दातव्यं, यतोहि सः किमपि न ददाति, अस्माभिः बहु किमपि तस्य कृते दातव्यम्। एवं वयं कुर्मः चेत् अस्माकं मनसि शान्तिः भवति। यः किमपि न अन्यं प्रति किमपि न ददाति, तं प्रति अपि यदि अहम्, अर्थात् यः कञ्जूस् इति वयं वदामः खलु हिन्दीभाषायां कञ्जूस्, तर्हि तादृशपुरुषः यः अस्ति तं प्रति अस्माभिः अधिकं धनं दातव्यम्, अधिकं किमपि दातव्यं। तदानीं किं भवति, अस्माकं मानसिकशान्तिः सम्यक् भवति। नो चेत् वयं चिन्तयामः सः पुरुषः एवमस्ति, बहु धनमस्ति, परन्तु किमपि न ददाति इति अस्माकं क्रोधः आयाति। तथा न भवेत्, परन्तु तं प्रति अपि अस्माभिः अधिकं दातव्यं। तर्हि अस्मिन् जगति केचन जनाः सन्ति ये मिथ्यावादिनः सन्ति। तर्हि मिथ्यावादी यः अस्ति तं प्रति अस्माकं व्यवहारः कथं भवति इति चेत् अस्माभिः सत्यवादी भवेत्। तदानीमेव तैः सह सङ्घर्षः सम्यक् भवति, अस्माकं सङ्घर्षे कौशलम् आयाति। सत्यवादी इत्युक्ते अन्धकारे यदा वयं गच्छामः तदानीम् अस्माकं हस्ते दीपः स्यात्। दीपः अन्धकारस्य विरोधः अन्धकारेण न भवितुम् अर्हति, अन्धकारस्य विरोधः दीपेन एव भवितुम् अर्हति। एवं कश्चन पुरुषः क्रोधितः अस्ति चेत् तस्य विरोधः किं सम्यक् भवति इति चेत् अक्रोधः एव सम्यक् भवति। यदा वयं क्रोधिताः न भवामः, वयं शान्ताः भवामः, तदानीम् अस्माकं मानसिकसन्तुलनं सम्यक् भवति, अस्माकं जयः अपि तस्मिन् सन्दर्भे सम्यक् भवति। अपि च अन्यः अपि विषयः अस्ति, यत् अस्मिन् जगति बहवः जनाः सन्ति यैः सह अस्माकं सम्पर्कः भवति। केचन जनाः अस्माकं कृते दुःखं ददति, केचन सुखं ददति। तर्हि ये जनाः अस्माकं कृते दुःखं ददति तैः सह अस्माकं प्रीतिः न भवति, अस्माकं मनसि तु दुःखं भवति, तैः सह यदा सम्भाषणं भवति तदानीं दुःखं भवति। अपि च अन्ये केचन जनाः सन्ति यैः सह अस्माकं सम्भाषणं भवति अथवा व्यवहारः भवति तदानीम् अस्माकं सुखं भवति। तर्हि तदानीमपि पुनः अस्माकं मनः उपरि गच्छति, अधोभागे गच्छति, कदाचित् उपरि कदाचित् अधोभागे, तत्तु सम्यक् नास्ति। मानसिकसन्तुलनम् आवश्यकं। तर्हि अस्माभिः यः पुरुषः अस्माकं कृते दुःखं ददाति तस्य कृते अपि अस्माकं व्यवहारः समानः भवेत्, यः सुखं ददाति तस्य कृते अपि व्यवहारः समानः भवेत्। यः दुःखं ददाति तस्य कृते
द्वेषः न भवेत्, द्वेषः न भवेत्। दुःखेषु सुखेषु अपि अस्माकं मनः समानरीत्या तुला अस्माकं मनः तुलाभूतं भवेत् दुःखेषु सुखेषु। तर्हि यदा दुःखं भवति तदानीम् उद्वेगः न भवेत्, यदा सुखं भवति तदानीम् आकाङ्क्षा न भवति। कदाचित् कस्यचित् पार्श्वे कदाचित् अन्यत् कुतश्चित् तत्र बहु धनं लभ्यते इति चिन्तयतु, तदानीं सः बहु सन्तुष्टः भवति, तस्य पादः भूमौ न भवति, उपरि एव भवति। तथापि न भवेत्। यदा कदाचित् कश्चन पुरुषः बहु दुःखितः भवति केनचित् कारणेन, सः किमपि कर्तुं न इच्छति, तत्र जीवितुम् अपि न इच्छति, तथापि न भवेत्। सुखं वा भवेत्, दुःखं वा भवेत्, यशः वा भवेत्, अपयशः वा भवेत्, सर्वदा अस्माकं मनः समानरीत्या भवेत्। अपि च तत्र एका कथा अस्ति। अत्र इत्युक्ते अत्र तत्र बुद्धः आसीत् खलु, गौतमबुद्धः। सः एकदा एकत्र सः गतवान्। तत्र भक्तजनाः सर्वे तं द्रष्टुं तत्र सर्वे आगतवन्तः। तत्र एकः व्यापारी अपि आसीत्। सो बहु कुटिलः आसीत्, अपि च तस्य व्यवहारः सम्यक् नासीत्। सः तु पतितः आसीत्। तस्य ये मित्रजनाः सन्ति ते सर्वे अपि बुद्धस्य भक्ताः जाताः। अनेन कारणेन सः व्यापारी बहु कुपितः आसीत्। मम मित्रजनाः सर्वे गताः, मम व्यवहारार्थं कोऽपि नास्ति, इदानीम् अहं तु एकाकी अस्मि इति कृत्वा सः बहु कुपितः आसीत्। सः अपि बुद्धं द्रष्टुम् आगतवान् आसीत्। सः बुद्धस्य दर्शनं कृतवान्। तर्हि बुद्धस्य समीपे गत्वा सः उक्तवान्, सः क्रोधितः, बहु क्रोधितः, बहु कुपितः भूत्वा बहु किमपि वदति, बहु किमपि क्रोधरूपेण बहु किमपि वदति, पुनः पुनः वदति। बुद्धः केवलं तत्र तथैव स्थितवान् आसीत्, किमपि न उक्तवान्, एवं स्थितवान्। तर्हि तत्र व्यापारी बहु कुपितः आसीत्। सः पृष्टवान्, अहं बहु किमपि वदामि, अहं कटुवचनानि वदामि, परन्तु भवान् किमपि न वदति, किमर्थं भवान् तूष्णीं तत्रैव तिष्ठति, किमपि न वदति, किमर्थम् इति सः पृष्टवान्। तदानीं बुद्धः उक्तवान्, अस्तु, भवान् यद् वक्तुम् इष्टवान् तत् सर्वं समाप्तं वा इति सः पृष्टवान्। तर्हि व्यापारी उक्तवान्, न, इतोपि अस्ति। तर्हि इतोपि किञ्चित् पुनः पुनः कुपितः, पुनः पुनः कटुवचनानि तेन उक्तानि। तदानीम् अन्ततो गत्वा इदानीं व्यापारी उक्तवान्, इदानीं समाप्तं, यत्किमपि मया वक्तव्यं तत् सर्वं मया उक्तम्, इदानीं सर्वं समाप्तम् इति तेन उक्तं। तदानीं बुद्धः उक्तवान्, अस्तु। इदानीं सः पृष्टवान्, बुद्धः पृष्टवान्, व्यापारीं पृष्टवान्, यदि भवान् दानं ददाति तदानीं दानस्य यद् वस्तु अस्ति तस्य स्वामित्वं कस्य भवति इति सः पृष्टवान्। तदानीं व्यापारी उक्तवान्, ओ, यस्य कृते अहं ददामि अथवा यस्मै अहं ददामि तस्य एव स्वामित्वं भवति, मम तु स्वामित्वं नास्ति, मया तु दत्तम् इति कृत्वा अन्यस्य एव स्वामित्वम् अस्ति इति उक्तवान्। तदानीं बुद्धः पृष्टवान् पुनः, अस्तु, यदि यस्मै भवान् ददाति सः न गृह्णाति, यद् भवान् ददाति, यद् वस्तु भवान् ददाति सः पुरुषः न गृह्णाति, तदानीं तस्य वस्तुनः स्वामित्वं कस्य भवति इति बुद्धेन पृष्टम्। तदानीं सः व्यापारी उक्तवान्, यदि तद् अन्यः पुरुषः मम वस्तु न स्वीकरोति तदानीं तस्य स्वामित्वं मम एव भवति इति उक्तवान्। अस्तु, एवम् अत्र एतावता भवान् यत्किमपि उक्तवान् मया न गृहीतं, यत्किमपि दत्तवान् तद् मया न गृहीतं, तर्हि इदानीं तस्य स्वामित्वं कस्य भवति इति सः पृष्टवान्। तदानीं तत्र व्यापारी किमपि सः वक्तुं न शक्नोति, सः तु लज्जितः अभवत्। एवं रीत्या यदा अन्यैः कटुवचनानि उच्यन्ते तदानीम् अस्माभिः किमपि न कर्तव्यं। यदि तस्य ग्रहणं न कुर्मः
तदानीं तत्तु अस्माकं तस्य अस्माकं मनसः विषये हानिः न भवति, अस्माकं मनः अपि सन्तुलितं भवति। एवं रीत्या सर्वदा यत्र यत्र क्लेशः भवति, कष्टाः भवन्ति लोके, यदा कदाचित् अन्यस्य अनुचितव्यवहारः भवति अस्माकं कृते, तदानीम् अस्माकं मनसि विपरीतभावना अस्माभिः स्वीकार्या। तेन किं भवति इति चेत् अस्माकं मनसि मानसिकशान्तिः भवति। यतोहि वयं सर्वे अपि मानसिकशान्तिमेव इच्छामः खलु। कदाचित् अपि अस्माकं मनः उपरि गच्छति, अधोभागे गच्छति इति तथा न इच्छामः खलु। अधोभागे गच्छति तु कदापि न इच्छामः। मनः अधोभागे गच्छति चेत् तदानीं तत्र अस्माकं व्यवहारः सम्यक् न भवति, यत्किमपि कार्यं वयं कुर्मः तत्र सम्यक्तया कर्तुं न शक्नुमः। इति कृत्वा अस्माकं मनः सर्वदा सन्तुलितं भवेत्। तदर्थम् अस्माभिः यत्नः करणीयः। अत्र यत्किमपि उक्तं तत्सर्वं तत्र एवमेव भवति इति नास्ति, तत्र अस्माभिः सङ्घर्षः करणीयः। यदुक्तं तद् विचिन्त्य सङ्घर्षः करणीयः। मैत्रीभावना, करुणा भवेत्। अन्यस्य सम्यक् कार्यमस्ति चेत् अस्माकं हर्षः भवेत्, अन्यं प्रति द्वेषः न भवेत्, सुखदुःखेषु समं भवेत्, पुण्यं वा पापं वा यत्किमपि भवतु समानम् अस्माकं मनः भवेत्। तदानीं किं भवति इति चेत् अस्माकं चित्तस्य प्रसादनं भवति, अस्माकं चित्तं शान्तं भवति, सन्तुष्टं भवति इति उक्त्वा इदानीम् अस्माकं करपत्रं प्रति गच्छामः। कोऽपि प्रश्नः वा? अस्तु, स्क्रीन् दृश्यते खलु? अस्तु, तर्हि इदानीम् अस्माकं विषयः अस्ति, अयं संसारः कः इति विषयः अस्ति। अस्माभिः उक्तं यत् ब्रह्म अनादि अनन्तसत्ता वर्तते इति उक्तं। तर्हि अत्र यदा सृष्टिः जायते तदानीं ब्रह्म स एव, तत्र तस्य विभागाः भवन्ति जीवात्मारूपेण। तर्हि जीवात्मनः सम्पर्कः तत्र मनुष्येन सह भवति, अन्येन जीवेन अपि सह भवति। इत्युक्ते तत्र संयोगः भवति जीवात्मनः अपि च मनुष्यस्य। अस्माभिः उक्तं यत् तत्र मनुष्यस्य कारणं भवति, परन्तु ब्रह्मणः कारणं नास्ति, जीवात्मनः अपि कारणं नास्ति। प्रथमतया आत्मनः आकाशः सम्भूतः, आकाशात् वायुः, वायोः अग्निः, अग्नेः आपः, अद्भ्यः पृथ्वी इति पृथ्वीतः अन्ये जीवाः, सस्यानि, पशवः, तदनन्तरं मानवाः उत्पन्नाः इति उक्तं। तत्र मानवेषु यद् चैतन्यं वर्तते तद् चैतन्यं पृथ्वीतः एव आगतं। पृथिव्यां कुतः आगतम् इति चेत् क्रमेण आकाशतः तत्र चैतन्यम् आगतम्। आकाशे चैतन्यं कुतः आगतम् इति चेत् साक्षात् ब्रह्मणः एव चैतन्यम् आगतं। तर्हि ब्रह्म एव अस्माकं जगतः कारणम् इति अस्माभिः उक्तं। तर्हि अत्र ब्रह्म तु सगुणब्रह्म, निर्गुणब्रह्म इति द्वेधा अस्ति। तर्हि निर्गुणब्रह्मणि प्रकृतिः वर्तते, परन्तु तस्य प्रकृतेः गुणस्य प्रभावः पुरुषस्य उपरि न भवति, यतोहि पुरुषेण अनुमतिः न दीयते। परन्तु सगुणब्रह्मणि तत्र पुरुषः अनुमतिं ददाति इति कृत्वा प्रकृतेः गुणाः पुरुषं गुणान्वितं करोति इति कृत्वा इदं जगत्, परिदृश्यमानं जगत् दृश्यते। अत्र भिन्न जीवाः, भिन्नभिन्नवस्तूनि भिन्नभिन्नरूपेण सन्ति अस्मिन् जगति। तर्हि तत्र
अस्य जगतः निर्माणार्थं सामग्री कुतः आगता इति चेत् यथा घटस्य निर्माणार्थं सामग्री अपेक्षिता तथैव अस्य जगतः निर्माणार्थं सामग्री कुतः आगता इति चेत् ब्रह्मविहाय अन्यत् किमपि नास्ति। तर्हि अत्र सामग्री तु पुरुषः एव सामग्री अस्ति। प्रकृतिः विशिष्टा शक्तिः वर्तते, तेन पुरुषस्य प्रकृतिः पुरुषाय आकृतिं ददाति इति कृत्वा पुरुषः एव जगद्रूपेण दृश्यते इति अस्माभिः उक्तम्। अत्र अस्मिन् जगति पुरुषः एव अस्ति, अन्यत् किमपि नास्ति। पुरुषः प्रकृतिः इति द्वे सत्ते एव स्तः, न अन्यत् किमपि नास्ति इत्यपि उक्तं। तर्हि अत्र एतदपि अस्माभिः चिन्तितमस्ति यत् अत्र एतत् जगत् सामग्री इति सामग्री तु उक्तम् अस्ति। तर्हि अत्र अस्मिन् जगति पुरुषः एव अस्ति, अन्यत् किमपि नास्ति। यत्किमपि अस्ति जगति सर्वं पुरुषः एव, पुरुषं विहाय अन्यत् किमपि नास्ति। इदं परिदृश्यमाने जगति यत्किमपि दृश्यते तत्सर्वं पुरुषः एव तादृश आकाररूपेण अस्ति प्रकृतेः प्रभावेन इति एतावता अस्माभिः चर्चितम्। इदानीं किञ्चित् अग्रे गच्छामः। ओके, इतः आरभ्यते। इदानीं किं सरिता भगिनी पठितुमिच्छति वा? सगुणब्रह्मण एव सर्वं जगत् निर्मितं। सगुणब्रह्म एव एतत् सृष्टिरूपेण प्रकटितं वर्तते। तर्हि सगुणब्रह्म सर्वव्यापी इति कथनम् अशुद्धमस्ति खलु। पुस्तके ब्रह्म वर्तते इति कथनेन पुस्तकं पृथक् सत्ता वर्तते, ब्रह्म तां सत्तां व्याप्नोति इत्यर्थः। एतेन पृथक् पृथक् सत्ताद्वयस्य आभासः भवति। ब्रह्म च सगुणब्रह्मः बहिः यत् पुस्तकं दृश्यते तच्च। एतत् सर्वथा अशुद्धं, यतः पूर्वमेव सर्वं ब्रह्म निर्मितम् इति स्थापितम्। ब्रह्मण एव सर्वस्य आकारः गृहीतः अस्ति। अतः सम्यक्तया वक्तव्यं चेत् एवं वक्तव्यं यत् पुस्तकं ब्रह्म अस्ति अथवा ब्रह्मण एव पुस्तकस्य अपि आकारः गृहीतः इति। अनेन ज्ञायते चेत् पुस्तकं ब्रह्म च द्वे पृथक् सत्ताद्वयं नास्ति, अपि च ब्रह्मणः पूर्वं पुस्तकं नासीत्। एषा एव सम्यक् अभिव्यक्तिः अस्ति, यतः ब्रह्म हि अनन्तं नित्यं च तस्मात् परं पूर्वं वा किमपि न विद्यते। ब्रह्मणः पूर्वं पुस्तकस्य अस्तित्वं न भवितुम् अर्हति स्म। वस्तुतः ब्रह्मणः पूर्वं किमपि न भवितुम् अर्हति स्म। प्रत्येकं रजसः बिन्दुः केवलं ब्रह्म एव अस्ति। अत्र सगुणब्रह्मण एव सर्वं जगत् रूपेण आकृतिं गृह्णाति इति उक्तम्। सगुणब्रह्मणस्य रूपे एव सृष्टिरूपेण परिवर्तितः अस्ति। अतः यदि वयं वदामः ब्रह्म सर्वं व्याप्नोति, तदा तु द्वे सत्ते स्तः, एकं व्याप्य एकं व्यापकम् इति द्वौ सत्ते वर्तते। इदं कथनं तु अशुद्धम् अस्ति। ब्रह्म एव एक एव सत्ता अस्ति, स ब्रह्म एव अन्यरूपेण परिवर्तते। ब्रह्मण विहाय किमपि अन्यं न भवति। ब्रह्मस्य पूर्वं पश्चात् वा किमपि न वर्तते। यदि वयं वदामः पूर्वं पुस्तकम् अस्ति, तदा तु ब्रह्मस्य अस्तित्वं नित्यम् अनन्तं वा न वर्तते। अतः ब्रह्म एव
नित्यं वस्तु अस्ति, सः पूर्वं पश्चात् सर्वदा अस्ति, सः एव अन्यरूपेण परिवर्तनं प्राप्नोति, तं विहाय किमपि सत्ता नास्ति। द्वे सत्ते न स्तः, अपि तु ब्रह्म एव वर्तते, स एव अन्यरूपेण आकृतिं गृह्णाति। समीचीनं भगिनी, धन्यवादः, सम्यक्तया उक्तवती। अत्र केवलं वक्तुम् इच्छामि, स्मारयितुम् इच्छामि, तत्र ब्रह्म इति नपुंसकलिङ्गशब्दः अस्ति, ब्रह्मणः इति षष्ठीविभक्तिः, ब्रह्मस्य इति न, ब्रह्मणः। अस्तु, समीचीनं। तर्हि इदानीम् अत्र अस्मिन् पुस्तके ब्रह्म वर्तते इति वदनम्, अपि च पुस्तकं ब्रह्म वर्तते इति वदनम्, अनयोः महान् भेदः अस्ति। इत्युक्ते पुस्तके ब्रह्म वर्तते इति यदि वदामः तर्हि ब्रह्म, सगुणब्रह्म सर्वव्यापी इति कथनम् अनुचितम्। यदि वयं वदामः पुस्तके ब्रह्म वर्तते इति वयं वदामः चेत् तदानीं तत्र सगुणब्रह्म सर्वव्यापी इति कथनम् अनुचितं भवति। अयमेव मुख्यविषयः, प्रधानः विषयः अस्ति अत्र। तर्हि अत्र वार्ता का इति चेत् यदि वयं वदामः पुस्तके ब्रह्म अस्ति, तर्हि तत्र पुस्तके ब्रह्म विहाय अन्यत् किमपि अपि अस्ति इति वयं वदामः खलु। पुस्तके ब्रह्म विहाय अन्यत् अस्ति इति वयं वदामः। इत्युक्ते ब्रह्माणं विहाय अन्यवस्तु अस्ति पुस्तके इति वयं वदामः। तर्हि यदि वयं वदामः पुस्तके सगुणब्रह्म वर्तते, तर्हि तत्र ब्रह्म विहाय अन्या सामग्री अपि तत्र वर्तते इत्यर्थः आयाति। एतत्तु न केवलम् अस्मिन् सगुणब्रह्म वर्तते, परन्तु अन्यवस्तु अपि तत्र वर्तते इति अर्थः अस्ति। अयमेव तत्र भेदः अस्ति। अस्माभिः किम् उक्तं, तत्र ब्रह्म एव सामग्री अस्ति, यस्मात् इदं जगत् निर्मितम् इति अस्माभिः उक्तम्। अन्यत् किमपि नास्ति इति उक्तं खलु। ब्रह्म एव सामग्री, यस्मात् ब्रह्म एव सामग्री अस्ति, तस्मात् तया सामग्र्या एव इदं जगत् निर्मितम् इति उक्तं। तर्हि तत्र अन्या सामग्री नास्ति इति अर्थः। अतः पुस्तके ब्रह्म अस्ति इति वयं वदामः चेत् अन्या सामग्री अस्ति इति अर्थः आयाति, तत्तु समीचीनं नास्ति। यतोहि एका एव सामग्री अस्ति जगतः निर्माणार्थं, तत्तु ब्रह्म एव। अतः तादृशव्यवहारः अस्माभिः, तादृशवाक्यं न वक्तव्यं। यदि पुस्तके ब्रह्म अस्ति इति वयं वदामः, इत्युक्ते तदानीं वयं वदामः ब्रह्म सर्वव्यापी नास्ति इति वयं वदामः इति कृत्वा अत्र यद् वयं वदामः तत् सम्यक्तया वक्तव्यं। यदि वयं वदामः तर्हि पुस्तकमेव ब्रह्म इति वक्तव्यं। पुस्तकं ब्रह्म, मम पुरतः यत्किमपि अस्ति, मम पुरतः पुस्तकम् अस्ति, पुस्तकं ब्रह्म अस्ति, तत्र सङ्गणकम् अस्ति, सङ्गणकं ब्रह्म अस्ति, दूरवाणी अस्ति, दूरवाणी ब्रह्म अस्ति, यत्किमपि मम पुरतः अस्ति, यत्किमपि अस्ति, तत्सर्वं ब्रह्म एव। ब्रह्म विहाय अन्यत् किमपि नास्ति तत्र। यस्मात् इदं जगत् तत्र यस्मात् अस्य जगतः निर्माणं भवितुम् अर्हति इति कृत्वा अत्र सम्यक्तया स्पष्टतया वक्तव्यं। पुस्तके ब्रह्म अस्ति इति न वक्तव्यं, परन्तु पुस्तकं ब्रह्म अस्ति इति वक्तव्यं। यतोहि पुस्तके ब्रह्म विहाय अन्यत् किमपि नास्ति, ब्रह्म विहाय अन्यत् किमपि नास्ति। अस्तु, सर्वं ब्रह्मतः एव सर्वं निर्मितम् अस्ति। इदं पुस्तकमपि ब्रह्म, अन्यत् यत्किमपि अस्ति सर्वमपि ब्रह्म इति वक्तव्यं। तदेव तस्य एव स्पष्टीकरणम् अत्र भवति। अत्र अस्मिन् जगति प्रत्येकं बिन्दुः केवलं ब्रह्म एव अस्ति, ब्रह्म विहाय अन्यत् किमपि नास्ति। अस्तु, इदानीं किञ्चित् अग्रे गच्छामः। तर्हि किं सरला भगिनी पठितुम् इच्छति वा? आं भगिनी, पठितुं शक्नोमि। कृपया। ब्रह्म सर्वसृष्टेः कारणं, ब्रह्म एव च प्रकृतेः पुरुषस्य च सामूहिकं नाम। तयोः कः सदा सृष्टि निर्माति, तयोः कः तदा सृष्टिं निर्माति। प्रकृति पुरुषयोः मध्ये
प्रकृतिः द्रव्यं वा पुरुषः द्रव्यं वा यस्मात् इयं सृष्टिः निर्मिता भवति इति अस्माभिः निर्धारणीयम्। प्रकृतिः अद्वितीया शक्ति कश्चन सिद्धान्तः अस्ति। पुरुषे गुणसम्पादनम् एव प्रकृतेः एकमात्रं कार्यम् अस्ति। प्रकृतिः केवलम् एका शक्तिः अस्ति, अतः सा आकारं ग्रहीतुं न शक्नोति, अन्यथा सा स्वस्याः गुणसम्पादनशक्तिं जहाति। अपरं च यदि प्रकृतिः सृष्टिः भवति तर्हि आकारं रूपं च दातुम् अन्या काचित् शक्तिः अथवा कश्चन सिद्धान्तः स्यात्। अन्या एका एव सत्ता ब्रह्मणि वर्तते, सा सत्ता अस्ति पुरुषः। सः पुरुष एव प्रकृतेः कृते रूपं दातुं शक्नुयात्। परन्तु प्रकृत्याः गुणान् वयम् अप्राप्य पुरुषः स्वस्य अस्तित्वम् अपि न ज्ञातुं शक्नोति। अतः पुरुषः प्रकृत्यै सृष्टिरूपं दातुं न शक्नोति, यतः स एतादृशं महत् कार्यं कर्तुं न शक्नोति। अनेन स्पष्टं भवति यत् प्रकृतिः सृष्टि आकारं न गृह्णाति, तथा च एतेन केवलं पुरुष एव अवशिष्टः यः एतानि रूपाणि ग्रहीतुं शक्नोति स्म। अतः यस्मात् द्रव्यात् सकलः सृष्टिः जाता तद् द्रव्यं पुरुष एव। प्रकृतिः पुरुषं गुणान्वितं कृत्वा पुरुषे भिन्नरूपाणि ददाति। पुरुषः च स्व इच्छया प्रकृतेः परिकल्पनानाम् अनुसरणं करोति। यथा कुम्भकारः स्वस्य परिकल्पना अनुसारेण मृत्तिकापिण्डम् आकारयति, तथा मृत्तिकापिण्डः पुरुषतुल्यः अस्ति। अपि च कुम्भकारः च शक्तिं ददाति, सः प्रकृतितुल्यः अस्ति। तथैव प्रकृतिः स्वेच्छा अनुसारम् एतान् सर्वान् आकारान् पुरुषाय ददाति जगत् निर्माणार्थम्। पुरुषः स्व इच्छया प्रकृतेः आज्ञाम् अनुसरति अस्याः सृष्टेः निर्माणार्थम्। इदानीं प्रश्नः अस्ति, पुरुषः सृष्टिनिर्माति वा प्रकृति सृष्टिनिर्माति वा पुरुषः प्रकृत्योः यदि संयोगः अस्ति तदानीं सृष्टिनिर्माणं भवति। तो यदि वयं केवलं ब्रह्म इति पुरुष स्वीकुर्मः तो वयं पूर्वं जानीमः पुरुष निराकार निराचल निर्ज्ञान इति वा सर्वं ज्ञाता अस्ति, किन्तु कर्तुं किमपि न कर्तुं शक्नोति इति तस्य सामर्थ्यं नास्ति। स्वस्य शक्ति स्वस्य किं रूपमस्ति तत् अपि न ज्ञातुं शक्नोति ब्रह्म। तो यदि प्रकृति तदा यदि प्रकृति वयं जानीमः प्रकृति सुप्ता अस्ति, पुरुष सुप्ता अस्ति, प्रकृति अपि सुप्ता अस्ति। यदि प्रकृति प्रचलति तदानीं पुरुषं यदि गुणान्वितं करोति तदा एव यत् निर्गुणं ब्रह्म अस्ति तत् सगुणं ब्रह्म वयं वदामः। तत् सगुणब्रह्म एव सृष्टेः निर्माणं कर्तुं शक्नोति। प्रकृति स्वयं एकाकी भूत्वा सृष्टि न कर्तुं शक्नोति, तत् सामर्थ्यं प्रकृत्यां नास्ति। प्रकृति पुरुषं यदि गुणान्वित करोति तदा ही प्रकृत्याः ये त्रयः गुणाः सन्ति, तमो रजो सत्वम्, अनेन पुरुषः गुणान्वित भवति। तदनन्तरम् एव पुरुषः अपादानकारम् अपि निमित्तं कारणं सृष्टि निर्माणस्य कृते भवति इति
अस्ति तत् प्रकृतेः शक्तिः कारणं यदि पुरुषः गुणान्वित भवति तदानीं सृष्टिनिर्माणं भवति, सृष्टेः निर्माणं भवति इति। यथा वयं कुम्भकार यदि वयं मृत्तिका उपयोगं कृत्वा पिण्डं पात्रं निर्माति, तत् कुम्भकार मृत्तिका द्वय मृत्तिका इति अपादानकारणं भवति, कुम्भकार इति निमित्तकारणं भवति, द्वयं भिन्नौ स्तः। किन्तु यदि पुरुषः अस्ति, प्रकृतिः अस्ति, यदि पुरुष गुणान्वित भवति तदानीं सगुणब्रह्म एव अपादानकारणमस्ति, मृत्तिका अपि तस्मात् भवति, कुम्भकार अपि सः एव भवति। तो इति भेदः अस्ति। कुम्भकार पात्र निर्माणम् अपि सृष्टेः निर्माता यत् पुरुषः सगुणब्रह्म भवति इति एक अस्ति। अपि कदा इति निर्माणं करोति इति स्व इच्छा इति यदि यदि गुणान्वित भवति ब्रह्म, निर्गुणब्रह्म, सगुणब्रह्म, तदानीं स्व इच्छा आगच्छति तस्य मनसि, तदानीम् एव इति निर्माणस्य प्रक्रिया भवति तदनन्तरम् इति। साधु भगिनि? समीचीनं समीचीनं भगिनि, समीचीनम्। इत्युक्ते एतावत् अस्माभिः ज्ञातं यत् ब्रह्म एव जगतः कारणम् इति ज्ञातं। ब्रह्म इत्युक्ते प्रकृतिपुरुषयोः अनयोः द्वयोः मिलित्वा नामकरणम् अस्ति ब्रह्म इति नामकरणं। तर्हि तयोः मध्ये प्रकृतिः पुरुषः अनयोः मध्ये केन सृष्टेः निर्माणं क्रियते इति प्रश्नः। तर्हि प्रकृतिः इति अद्वितीया शक्तिः इति वयं ज्ञातुं शक्नुमः। तया शक्त्या जगतः निर्माणं कर्तुं शक्यते वा इति चेत्, यदि प्रकृतिः एव जगद्रूपेण आकारं स्वीकरोति इति चिन्तयामः चेत् तदानीम् अन्येन प्रकृतेः गुणान्वयः अन्येन करणीयं भवति। तर्हि अन्येन तस्य कृते शक्तिं दातव्यं। तर्हि सः कः भवितुमर्हति इति चेत् तत्र तु केवलं प्रकृतिः पुरुषः इति द्वे एव सत्ते स्तः। तर्हि पुरुषेण प्रकृतेः कृते शक्तिः दत्ता वा इति चेत् तर्हि तथा न भवितुमर्हति। यतोहि प्रकृतेः प्रभावं विना पुरुषः स्वस्य अस्तित्वमपि सः ज्ञातुं न शक्नोति। अतः कथं प्रकृतेः कृते आकारं दातुं शक्नोति, तथा न भवितुमर्हति इति कृत्वा अत्र पुरुषेण एव साक्षात् जगद्रूपेण आकारं पुरुषेण एव स्वीकृतमस्ति। प्रकृतिः केवलं पुरुषस्य गुणान्वयं करोति प्रकृतिः इति कृत्वा तत्र प्रकृतिः एव सामग्री यस्मात् यस्याः जगतः निर्माणं जातं। तर्हि तदुक्तं। तर्हि तत्र पुरुषः अनुमतिः, पुरुषेण अनुमतिः दातव्या, तदानीमेव प्रकृतिः किमपि कर्तुं शक्यते। पुरुषेण अनुमतिः न दीयते चेत् तदानीं प्रकृत्या किमपि कर्तुं न शक्यते। यदा पुरुषः अनुमतिं ददाति तदानीं प्रकृतिः पुरुषस्य गुणान्वयं करोति। तदानीं पुरुषः जगति यानि वस्तूनि सन्ति तेषां रूपाणि पुरुषः स्वीकरोति, तेषाम् आकारं स्वीकरोति पुरुषः। यथा एकः कुम्भकारः अस्ति, सः मृत्तिकां स्वीकृत्य घटरूपेण आकारं ददाति। तत्र मृत्तिका पुरुषः इति वयं चिन्तयितुं शक्नुमः। तत्र यः कुम्भकारः अस्ति, यः शक्तिं ददाति, तत्र कुम्भकारः प्रकृतिरूपेण अस्ति इति वयं चिन्तयितुं शक्नुमः। एवम् अत्र जगति प्रकृतिः एव तत्र आकारं ददाति, पुरुषं स्वीकृत्य पुरुषस्य आकारं ददाति। इदं अस्य जगतः निर्माणार्थम् इति वक्तुं शक्नुमः।
स्पष्टमस्ति वा अत्र कोऽपि प्रश्नः वा? अस्तु, इदानीम् अग्रे गच्छामः। तत्र शान्ता भगिनी पठितुम् इच्छति वा? पठामि। पुरुषः एव सर्वेषु सृष्टिरूपेषु प्रक्षिप्तः वर्तते। सः एव द्रव्यं यस्मात् सर्वं निर्मितम् अस्ति। परन्तु पुरुषस्य चैतन्यं पुरुषः तु चैतन्यं पुरुषस्तु चैतन्यम्, अतः अस्यां सृष्टौ सर्वस्य चैतन्यं वर्तते। जगति किञ्चिदपि नास्ति यत् स्थूलं, निर्जीवम् अथवा चैतन्यहीनम् अस्ति। घनिष्ठिका, कृतकाष्ठम् अथवा पृथिवी या सामान्यतया स्थूला निर्जीवा इति गण्यते, सा सर्वथा तथा न भवति। ते सर्वे अपि चैतन्यसत्तायाः अर्थात् पुरुषस्य रूपाणि सन्ति। ते स्थूलाः चैतन्यहीनाः च भवन्तुं न अर्हन्ति। तथापि एते सर्वे स्थूलाः निर्जीवाः चैतन्यलेशाः चेति रूपेण दृश्यन्ते, यतो हि प्रकृतेः आज्ञाम् अनुसृत्य यस्यां दशायां प्रकृतिः पुरुषं स्थापयितुम् इच्छति, तस्यामेव दशायां पुरुषः तिष्ठति। पुरुषस्य एक एवं रूपम् अस्ति, इष्टिका। सा इष्टिका प्रकृत्या गुणान्विता जाता। तथा च पुरुषः प्रकृतेः इच्छानुसारं तस्याम् अवस्थायामेव तिष्ठति। प्रकृतिः अत्र पुरुषम् इष्टिकारूपेण स्थापयितुम् इच्छति। अतः पुरुषः स्वं स्थूलः निर्जीवः पदार्थः इति मत्वा इष्टिकावत् तिष्ठति। इष्टिका स्वस्थाया चैतन्यस्य विस्तारं कर्तुम् असमर्था निर्जीवावस्थायां च तिष्ठति, यतो हि सा प्रकृतिगुणेन गुणान्विता। प्रकृतेः प्रभावेन सा निर्जीवा स्थूला च दृश्यते, यद्यपि तस्याः चैतन्यमस्ति। अतोऽस्मिन् लोके स्थूलं किमपि नास्ति। सर्वाणि वस्तूनि चैतन्यस्य अथवा पुरुषस्य रूपान्तरितरूपमेव अस्ति। किं वदन्ति चेत् ब्रह्म एव सर्वं सृष्टिकरोति। सृष्टिरूपेषु सर्वेषु पुरुषः एव मुख्यरूपेण प्रक्षिप्तः भवति। किं द्रव्यं निर्माणं भवति, किमेव वस्तु जगतां वयं पश्यामः, सर्वे स्थूलरूपेण घनिष्ठिकारूपेण मृत्तिकाष्ठं कोऽपि भवेत्, तत्सर्वं पुरुषस्य चैतन्येन एव वयं स्थूलः वा चैतन्यहीना वा भवितुम् अर्हति। चैतन्यलेशाः निर्जीवाः स्थूलाः दृश्यन्ते। प्रकृति विना किमपि रूपं वयं न दृश्यामः चेत् प्रकृति एव गुणान्विता जाता। उदाहरणेन इष्टिका स्वस्य चैतन्यं नास्ति, परन्तु प्रकृतस्य गुणेन तथा पुरुषस्य चैतन्येन एव
नाम इष्टिका एव जानीमः। प्रकृते प्रभावेन सा निर्जीवा स्थूला च दृश्यते, यद्यपि तस्य चैतन्यं स्वयमेव अस्ति। अतोऽस्मिन् लोके स्थूलं किमपि नास्ति। सर्वाणि वस्तूनि चैतन्यस्य पुरुषस्य एव रूप अन्तर्रूपमेव अस्ति। पुरुषः सर्वे वस्तूनि अन्तरात्मेन विद्यते इति साध्यम्। समीचीनं भगिनि, समीचीनम्। इत्युक्ते अत्र सम्यक् भगिनि, धन्यवादः। अस्मिन् जगति यत्किमपि निर्मितं यत्किमपि दृश्यते तत् सर्वं ब्रह्मरूपमेव। अत्र ब्रह्म एव द्रव्यं यस्मात् जगत् निर्मितं वर्तते खलु। अतः अत्र जगति किमपि नास्ति यद् चैतन्यं नास्ति। यत्किमपि दृश्यते तत् सर्वं चैतन्यस्य एव परिवर्तितं रूपम् अस्ति। इत्युक्ते जगति वयं किं तत्र इष्टिकां वयं पश्यामः अथवा तत्र पाषाणखण्डं वयं पश्यामः। पाषाणखण्डः स्थूलः अस्ति, निर्जीवः इव दृश्यते खलु, परन्तु तदपि चैतन्यस्य एव परिवर्तितं रूपम् अस्ति। तदपि चैतन्यमेव, पाषाणखण्डः अपि चैतन्यं, निर्जीवः अस्ति खलु। इत्युक्ते तत्र सृष्टिप्रक्रियायां तत्र यदा पुरुषः प्रकृतेः गुणेन अथवा गुणैः सः स्थूली भवति, तदानीं सः पाषाणखण्डरूपेण तिष्ठति, निर्जीवः इव तिष्ठति, परन्तु वस्तुतः तदपि चैतन्यम् एव, तदपि पुरुषः एव। अस्मिन् यत्किमपि लोके दृश्यते तत्सर्वं पुरुषस्य एव भिन्नं रूपम् अस्ति। पुरुषं विहाय अन्यत् किमपि नास्ति। अतः वयं चिन्तयितुं शक्नुमः अत्र यत्किमपि अस्ति तत् पाषाणखण्डः एव अस्ति इति कृत्वा तत् चैतन्यं नास्ति इति न। अत्र यत्किमपि भवतु, नाम इष्टिका वा भवतु अथवा काष्ठं वा भवतु अथवा तत्र पाषाणखण्डः भवतु, यत्किमपि भवतु, सर्वं यद्यपि निर्जीवः इव दृश्यते, परन्तु वस्तुतः प्रकृतेः गुणस्य प्रभावेन तादृशं तद् तिष्ठति, परन्तु वस्तुतः तत् सर्वमपि पुरुषः एव। पुरुषं विहाय अत्र किमपि नास्ति, सर्वं पुरुषस्य परिवर्तितं रूपम् इति अत्र उक्तमस्ति। तर्हि इदानीं किञ्चित् अग्रे गच्छामः। तत्र किं सरिता भगिनी अग्रिमं करोति वा? यः पुरुषः सूक्ष्मसत्ता वर्तते सः यदा प्रकृत्या गुणान्विता भवति तदा स्थूलः दृश्यते इति पूर्वमेव उपपादितम्। तस्याम् अवस्थायां यथा तस्य चैतन्यस्य विस्तारः कर्तुं न शक्यते, ततः सः न्यूनतरं चैतन्यं धारयति इति भासते। पुरुषः क्रमेण अधिकाधिकः स्थूलः दृश्यते। अन्ते च सः क्षितितत्त्वस्य अथवा पृथिव्याः स्थूलतं रूपं गृह्णाति, यत्र वयं तं निर्जीववस्तुरूपेण पश्यामः। तत्र तस्य चैतन्यं सर्वथा सुप्तम् अस्ति। एवं प्रकृतेः प्रभावः यदा अधिकः भवति तदा स पुरुषः अधिकः स्थूलः दृश्यते। यदा प्रभावः न्यूनः भवति तदा स तु सूक्ष्मतरः भवति। इदानीं सः पुरुषः सूक्ष्मसत्ता अस्ति, प्रकृत्या किञ्चित् स्थूल वर्तते। यदा प्रकृति पुरुषं गुणान्वितं करोति तदा पुरुषः स्थूलरूपेण दृश्यते, किन्तु तस्य चैतन्यं सर्वथा भवति एव। स जगति किञ्चिदपि वस्तु अस्ति तत्तु चैतन्यम् एव वर्तते, यतोहि सः वस्तु पुरुषेण एव निर्मितम् अस्ति। अतः चैतन्यं तु सर्वं वर्तते, किन्तु दृश्यमानरूपेण चैतन्यस्य विस्तारं न भवति। अतः वस्तु स्थूलरूपेण दृश्यते। तत्र प्रकृत्याः प्रभावम् अधिकं वर्तते। यदा
प्रकृत्याः प्रभावः न्यूनम् अस्ति तद्वस्तु किञ्चित् सूक्ष्मतरः अस्ति। यदा प्रकृत्याः प्रभावः अधिकम् अस्ति तदा वस्तु स्थूलरूपेण वर्तते, किन्तु वास्तविकरूपेण सर्वदा चैतन्यं वर्तते एव, यतोहि सर्वं वस्तु पुरुषेण चैतन्यम् एव निर्मितम् अस्ति। समीचीनं भगिनि, सम्यक्तया उक्तवती। तर्हि अत्र अस्माभिः उक्तं पुरुषः एव सामग्री यस्याः जगतः निर्माणं जातम् इति उक्तं। प्रकृतिः तु अद्वितीया बलम् अस्ति। तर्हि यदा यदा पुरुषः इष्टिकारूपेण भवति तदानीम् इष्टिकावत् तिष्ठति यावत्पर्यन्तं तत्र अन्या शक्तिः न आगच्छति येन तस्याः परिवर्तनं भवितुम् अर्हति। अत्र अस्माभिः स्मर्तव्यं यत् अत्र अस्मिन् जगति बुद्धिशक्तिः तु अत्र या कापि प्रक्रिया अस्ति तत्र बुद्धिशक्तिः तु पुरुषः एव अस्ति। प्रकृतिः स्वस्याः कार्यं सा करोति, परन्तु सा तु मास्टर् मैण्ड् नास्ति। अत्र मास्टर् मैण्ड् तु पुरुषः अस्ति। प्रकृतिः तु तत्र बलम् अस्ति। यदा पुरुषः अनुमतिं ददाति तदानीं प्रकृतिः स्वस्याः कार्यं सा करोति। यद् करणीयं तत् सा करोति, येन अत्र जगति यत्किमपि अस्ति तत्तु चैतन्यम् अस्ति इव न भासते, परन्तु अत्र स्मर्तव्यं यत् अत्र जगति चैतन्यं विहाय अन्यत् किमपि नास्ति। चैतन्येन एव सर्वं निर्मितं, सर्वं चैतन्यम् एव। अतः अत्र जगति किमपि स्थूलम् अस्ति इति न मन्तुं शक्यते। यद्यपि स्थूलम् इव भासते, इत्युक्ते तत्र चलनं नास्ति, किमपि नास्ति, इनानिमेट् तथा तिष्ठति, परन्तु तदपि इनानिमेट् नास्ति। क्रूड् दृश्यते, स्थूलः एव दृश्यते, परन्तु स्थूलं नास्ति। सर्वं जगति पुरुषेण एव सर्वं निर्मितमस्ति। अत्र स्थूलं सूक्ष्मः स्थूलः इति अत्र उक्तमस्ति। तत्र यत्र चैतन्यम् अधिकम् अस्ति तत्र सूक्ष्मः इति वयं वदामः। यत्र चैतन्यम् अधिकं न दृश्यते, इत्युक्ते यथा क्षितितत्त्वम् अस्ति खलु, क्षितितत्त्वं सालिड् मैटर्, तद् यदा पुरुषः प्रकृतेः प्रभावेन अधिकप्रभावेन स्थितितत्त्वरूपेण तिष्ठति तदानीं निर्जीवः एव तिष्ठति। तदानीं तत्र चैतन्यम् अस्ति वा इति अस्माकं संशयः भवति। यथा पाषाणखण्डे चैतन्यं नास्ति, पुरुषः नास्ति इति भासते, परन्तु यदा शुनके वा मनुष्ये वा वयं पश्यामः तत्र चैतन्यम् अस्ति, पुरुषः अस्ति इति स्पष्टं भवति। परन्तु यत्र प्रकृतेः प्रभावः अधिकः भवति तद्वस्तु इतोपि स्थूलतरं भवति। यत्र प्रकृतेः प्रभावः अधिकः प्रभावः नास्ति तदानीं तद्वस्तु सूक्ष्मतरं भवति इति अत्र उक्तमस्ति। तर्हि इतोपि एकं वयं स्वीकर्तुं शक्यते। सरलभगिनी अग्रिमं करोति वा? अस्तु। पुरुषादेव विश्वस्य निर्माणं जातम् अस्ति। पुरुष आदि एव खलु, आदि एव विश्वस्य निर्माणं जातम् अस्ति। पुरुषात् एव विश्वस्य निर्माणं जातम् अस्ति। अर्थात् यदा पुरुषः प्रकृत्या गुणान्वितः भवति तदा स स्व आत्मना जगत् निर्माति। पुरुषः सूक्ष्मसत्ता वर्तते इति वयं जानीमः। अयं विषयः विचाररूपेण एवं प्रशंसितुं शक्यते। तथापि चन्द्र सूर्य नक्षत्र ग्रहा वायुमण्डलं पृथ्वी च ये सूक्ष्मपुरुषात् निर्मिताः ते सर्वे अपि सृष्टौ लभन्ते। सूक्ष्मतया एषा सृष्टिः निर्मिता क्रमेण स्थूलाकारं प्राप्य इति अस्माभिः अङ्गीकर्तव्यम्। पुरुषः सूक्ष्म इति युक्त्या वयं पूर्वमेव निरूपितवन्तः। अतः यदि स्थूलजगत् अस्मात् सूक्ष्मसत्तायाः निर्मितम् अस्ति तर्हि अस्य जगतः बीजम् अस्यां सूक्ष्मसत्तायां विद्यमानं स्यात्। प्रकृत्या सूक्ष्मसत्ता गुणान् प्राप्य अस्मिन् विस्तृते जगति अंकुरयति। तथैव क्षीरात् वयं घृतं प्राप्नुमः,
यतो हि क्षीरे अन्यरूपेण विद्यमानत्व आदि एव विद्यमानत्वात् एव विद्यमानत्वात् एव यदि पुरुषे स्थूलजगतः बीजं विद्यते स्म तर्हि पुरुषः सूक्ष्म अथवा केवलं विचाररूपेण अवगम्यमानः इति वक्तुं न शक्यते। सूक्ष्म इति उक्ते किमपि यत् केवलं विचाररूपेण अवगन्तुं वा प्रशंसितुं वा शक्यते, अपि च यस्मिन् किमपि स्थूलत्वं नास्ति। आकाशभूते कोऽपि प्रतीयमान स्थूलपदार्थः न लभ्यते, तथापि च स्थूल इति कथ्यते यतः शब्दः तस्य माध्यमेन गन्तुं शक्नोति। आकाशभूतस्य परिमाणं नास्ति, न च ग्राह्यम् अस्ति तत्त्वं भवति, तथापि आकाशे तादृशगुणः विद्यते। अस्य गुणस्य माध्यमेन ध्वनितरङ्गाः गन्तुं शक्यन्ते इत्यतः एव आकाशभूतं स्थूलम् इति उच्यते। कस्यचित् वस्तुनः उपस्थित्या यदि तस्य परिचयः भवति तर्हि तत् सूक्ष्मम् अथवा विचाररूपेण अवगम्यमानम् इति वक्तुं न शक्यते। पुरुषः सूक्ष्म इति वक्तुं न शक्यते यदि तस्मिन् जगत् बीजं वर्तते, सः स्थूलः स्यात्, परन्तु पुरुषः सूक्ष्म इति पूर्वमेव स्थापितम्, अतः स्थूलजगत् बीजं तस्मिन् स्थातुं न शक्नोति। इदानीम् अस्ति यदि पुरुषः सूक्ष्म अस्ति अपि यत् जगत् वयं स्थूलजगत् वयं पश्यामः, तो कथं सूक्ष्म पुरुषात् स्थूलजगत् निर्माणं भवति इति कथं भवति इति वयं उपरि दृष्टवन्तः। यदि प्रकृति सूक्ष्मपुरुषं गुणान्वित करोति, तदा यदि पुरुष गुणान्वित भवति तदानीं प्रकृत्या प्रभावेन स्थूलं परिवर्तनं भवति। यथा वयं पुरुषात् आकाशं ये पञ्चभूतानि सन्ति, आकाश सूक्ष्मतमम् अस्ति। आकाश तेज आकाश वायु तेज आप पृथ्वी, ये पञ्चभूतानि उत्तरोत्तर पृथ्वी उत्तरोत्तर आकाश सूक्ष्मम् अस्ति, पृथ्वी स्थूलतमं भवति, आकाश सूक्ष्मतमं भवति। किन्तु वयं दृष्टवन्तः आकाशे शब्दस्य तन्मात्रा अस्ति। आकाश आश्रयं शब्दस्य आश्रयम् अस्ति आकाशे। यदि आकाश शब्दं गृह्णाति तत् सूक्ष्मं न भवितुं शक्नोति। अतः आकाशात् अपि कश्चन सत्ता अस्ति, तस्मात् सूक्ष्मतर अस्ति। तत् सूक्ष्मतरसत्ता वयं पुरुषम् एव वदामः। तो तत् यदि पुरुषः सूक्ष्म अस्ति, गुणान्वित भवति, तदनन्तरं यदि एते गुणान्वित भूत्वा भूतानि यत् वयं दृष्टवन्तः पञ्चभूतानि इति, यदि सृष्टाकार भवति तेषां, इति अवगम्यते अस्माभिः तत् पुरुष एव बीजरूपेण जगतः बीजरूपेण पुरुषे वर्तते इति भवति। इति वयं पूर्वं दृष्टवन्तः निर्गुण ब्रह्म सगुण ब्रह्म। सगुण ब्रह्मणि एव बीजरूपेण जगतः बीजमस्ति। तस्मात् एव सृष्टि
निर्माणं भवति अङ्कुररूपेण यदि प्रकृत्याः प्रभावम् अस्ति इति अस्ति साधु भगिनी। आमामां सम्यक् भगिनि। अत्र केवलं स्पष्टीकर्तुं वक्तुम् इच्छामि, अत्र स्थूलः सूक्ष्मः इति यदा वयं वदामः तस्य अर्थः कः इति चेत् स्थूलः इत्युक्ते यत्र तन्मात्राणि गन्तुं शक्नुवन्ति तद् सः पदार्थः स्थूलः इति वदामः। यत्र तन्मात्राणि गन्तुं न शक्नोति सः पदार्थः सूक्ष्मः इति वदामः। यथा पुरुषं द्रष्टुं न शक्नुमः यतोहि पुरुषे तन्मात्राणि न सन्ति, परन्तु पुस्तकं द्रष्टुं शक्नुमः यतोहि तत्र तन्मात्राणि सन्ति। इत्युक्ते तन्मात्राणि इत्युक्ते शब्दतन्मात्रम् अथवा स्पर्शतन्मात्रं, रूपतन्मात्रं, रसतन्मात्रं, गन्धतन्मात्रम् इति अस्माभिः दृष्टं खलु। तन्मात्रम् इत्युक्ते आकाशस्य अस्माकं अवगमनं भवति यतोहि तत्र शब्दतन्मात्रं गच्छति। अपि च पुस्तकस्य ज्ञानं भवति यतोहि तत्र रूपतन्मात्रम् अस्ति। एवं रसस्य आस्वादः भवति यतोहि तत्र खाद्यपदार्थात् रसस्य आस्वादः भवति यतोहि तत्र रसतन्मात्रम् अस्ति इति। एवं यत्र तन्मात्राणि सन्ति केवलं तदेव तत्र स्थूलः इति वयं वदामः। यत्र तन्मात्राणि न सन्ति तद् सूक्ष्मः इति वदामः। यथा तत्र सरलाभगिनी उक्तवती आकाशे एकमेव तन्मात्रम् अस्ति, तत्र शब्दतन्मात्रम् इति कृत्वा तद् इतोपि सूक्ष्मः अस्ति वायोः अपेक्षया, यतोहि वायौ तन्मात्राद्वयम् अस्ति। तत्र स्पर्शतन्मात्रम् अपि च तत्र शब्दतन्मात्रमपि अस्ति। अपि च वयम् अग्रे पश्यामः चेत् अग्नौ तत्र रूपतन्मात्रम् अपि अस्ति, स्पर्शतन्मात्रमपि अस्ति, शब्दतन्मात्रमपि अस्ति। जले वयं पश्यामः चेत् इतोपि रसतन्मात्रमपि अस्ति। तत्र पृथिव्यां वयं पश्यामः चेत् गन्धतन्मात्रमपि अस्ति। पृथिव्यां तु पञ्चतन्मात्राणि सन्ति इति कृत्वा पृथ्वी स्थूलतमम् अस्ति पूर्वस्मात् भूतात्। एवं रीत्या वयं पश्यामः चेत् यत्र तन्मात्राणि सन्ति, यत्र तन्मात्राणि गच्छन्ति तद् सः पदार्थः स्थूलः इति वदामः। यत्र तन्मात्राणि न भवन्ति तत्र सूक्ष्मः इति वदामः। तर्हि पुरुषः एव वास्तविकसामग्री यस्मात् यस्याः जगतः निर्माणं जातं। पुरुषे तन्मात्राणि न गच्छन्ति इति कृत्वा पुरुषः सूक्ष्मः अस्ति। इदं परिदृश्यमानं जगत् वयं पश्यामः चेत् अत्र तु सर्वस्य ज्ञानम् अस्माकं भवति, तत्र सर्वत्र तन्मात्राणि सन्ति। तर्हि अत्र जगत् स्थूलं वर्तते। तादृशस्थूलस्य जगतः स्थूलजगतः बीजं यदि पुरुषे अस्ति तर्हि कथं पुरुषः सूक्ष्मः इति वक्तुं शक्नुमः। यथा तत्र घृतम् अस्ति, घृतं तु क्षीरे वर्तते, तर्हि घृतस्य बीजं क्षीरे वर्तते इति कृत्वा यदा घृतस्य मतनं भवति तदानीं तत्र क्षीरस्य मतनं भवति तदानीं घृतम् अस्माभिः प्राप्तुं शक्नुमः। तर्हि घृतस्य बीजं क्षीरे वर्तते, एवं जगतः बीजं पुरुषे वर्तते। यदि जगतः स्थूलभूतस्य जगतः बीजं पुरुषे वर्तते चेत् कथं वा पुरुषः सूक्ष्मः इति वक्तुं शक्नुमः। परन्तु अस्माभिः पूर्वम् उक्तं यत् पुरुषः तु सूक्ष्मः वर्तते इति उक्तम्। इति कृत्वा अत्र कश्चन क्लेशः भवति। पुरुषः सूक्ष्मः इति अङ्गीकर्तव्यं चेत् तत्र जगतः बीजं तस्मिन् न भवितुम् अर्हति, अथवा पुरुषः स्थूलः इति अस्माभिः अङ्गीकर्तव्यम् इति तादृश क्लेशः भवति। तादृशसंशयस्य निवारणं परिहारः कथं भवति इति क्षम्यताम् अग्रिमपरिच्छेदे उक्तमस्ति। तद् अग्रिमसप्ताहे वयं पठिष्यामः। एतावता कोऽपि प्रश्नः अस्ति वा? एकं यदि भवती प्रारम्भे उक्तवती न सुखदुःखलाभ हानि इति जयाजयोति समत्वं भवति, तो एकम् एव उक्ति अस्ति भगवद्गीतायां समत्वं योग उच्यते इति। समत्वं योगः उच्यते। सम्यक् उच्यते।
समत्वं मनसि समत्वं भवेत् तदानीं तदेव योगः यत् भवति। क्रोधः इति भवती उक्तवती तस्य अध्याय द्वितीय अध्यायस्य 2+6 वा 3+6 द्वयं श्लोकम् अस्ति। तत्र कथं क्रोधात् समोहात् विस्मृत्यस्य बुद्धिनाश इति भवति। तस्मात् पूर्वं कथं क्रोधम् आगच्छति, ध्यायान् विशन्ति विषयान् ध्यायति पुंसः काम उच्यते कामात्। तदनन्तरं यदि कामस्य पूर्तिः न भवति तदानीं क्रोधः भवति, यदि कामस्य पूर्तिः भवति तदा लोभः भवति इति 8 सोपानानि भवन्ति इति तत्र स्पष्टतया दत्तमस्ति इति। समीचीनं इत्युक्ते तत् सर्वम् अस्माभिः अवगतं, परन्तु व्यवहारे अस्माभिः आनेतव्यम् इति खलु। अस्माभिः सर्वैः यत्किमपि अवगतम् कथम् आचरणं करणीयं तस्य भवती उक्तवती। यत् अवगतं तत् सर्वम् अवगतं, परन्तु व्यवहारे कथम् आनेतव्यम् इत्यस्मिन् विषये एव मया उक्तम्। इत्युक्ते तत्र लोके सर्वे जानन्ति क्रोधः न करणीयः इति न जानीमः वा? वयं सर्वे जानीमः क्रोधः न करणीयम् इति वयं पुनः पुनः सर्वत्र शृण्मः, परन्तु क्रोधः न करणीयः यदा तादृशसन्दर्भः अस्ति चेत् कथं व्यवहर्तव्यम् इति विषये एव मया उक्तम्। अत्र विपरीतभावना स्वीकरणीया इति खलु। बहु लाभदायकः अस्ति अयं विषयः, यद् मया बहु लाभदायकः अस्ति। यदा वयं सर्वदा तत् स्मरामः अपि च व्यवहारे आनयामः चेत् तत्र जीवनं बहु सम्यक् भवति, सुखदायकं भवति जीवनं। तदानीम् अस्माकं मनः सर्वदा शान्तमेव भवति। Negative to be turned into positive. Exactly. You told us today. Yeah. Very important. तदानीम् अस्माकं मनः सर्वदा शान्तं भवति। इत्युक्ते तदेव मुख्यविषयः खलु। मनश्शान्तिः एव सर्वे इच्छन्ति खलु। तत् कथं प्राप्तुं शक्नुमः इति एव व्यवहाररूपेण उक्तमस्ति। बहु सम्यक् अस्ति, बहु सम्यक् अस्ति। यदा व्यवहारे आनयामः बहु उत्तममस्ति। भवन्तः सर्वे अपि प्रयत्नं कुर्वन्तु यदा कदाचित् तस्य आवश्यकता अस्ति। समीचीनं। तर्हि अत्र स्थगनं कुर्मः। भवती अयं करपत्रमपि प्रेषितवती वा? किम् अस्ति भगिनि? अयं करपत्रं प्रेषितवती वा? वेब्सैट् मध्ये स्थापितम् अस्ति भगिनि, अस्माकं वेब् पेज् मध्ये। तस्य लिङ्क् अपि अहं प्रेषयामि खलु। ध्वनिमुद्रणं यत्र अस्ति तत्रैव अस्ति करपत्रमपि। ध्वनिमुद्रणस्य लिङ्क् अहं प्रेषयामि, तत्रैव करपत्रमपि अस्ति। ओके, तर्हि अत्र स्थगनं कुर्मः। धन्यवादः। नमस्कारः। नमस्कारः।